शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न देवं देवो न खलु कुशलः स्पन्दितुमपि अत स्वामाराध्यां विरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति नीयांसं पांसुं तव रुहभवं। विरिञ्चित् सञ्चिन्वन् विरचयति लोकान विकलम् महत्येन शौरिः कथमपि सहस्रेण शिरसां हरः संशुद्ध्यैनम् भजति भसितो भसितोूलनविधिम् विद्यानाम् अन्तस्तिमिरमिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दसृतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्म जलधो निमग्नानां दंष्ट्रा मुररिपुवलाहस्य भवति स्वदन्यः पाणिभ्यामभय वरदो गणः त्वमेका नैवासि प्रकटित वराभीत्यभिनया भयात्रातुम् दातुम् फलमपि च वाञ्छासमधिकम् शरण्ये लोकानाम् तव विचरणावेवनिपुनौ हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि नत्वा प्रतिनयन लेह्येण वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता